यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मज। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मज। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मज। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मज। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मज। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन
रक्ष रक्ष हरिहरात्मजा। हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन
रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन
रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभवेन रक्ष रक्ष हरिहरात्मजा। ॐ हरिहरपुत्र अय्यप्प स्वामिने नमः। आत्मप्रदक्षिण शिरः साष्टांग नमस्कारां समर्पयामि।